अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। वक्फ संशोधन विधेयकं संसदा अभ्युपगतम्। राज्यसभायां विधेयकपक्षे 28% मतानि प्राप्तानि। इदानीं राष्ट्रपतेः सहमत्या निर्मितः भविष्यति विधिः। प्रशासनेन कथितं नवविधिना कोटिशः इस्लाम मतावलम्बिनः भविष्यन्ति लाभान्विताः। संसदि पारितङ्गतं मणिपुरे राष्ट्रपति शासन संबद्धः वैधानिक प्रस्तावः। विमानन वस्तुषु हितसुरक्षा संबद्धं विधेयकमपि पारितम्। तावत् अर्थसङ्कल्पसत्रस्य अस्ति अद्य अन्तिमं दिनम्। थाईलैंड देशे अद्य बिम्स्टेक शिखर सम्मेलने सम्मिलितः भवेत् प्रधानमन्त्री नरेन्द्र मोदी। अनेकेषां देशानां नेतृभिः समम् अपि कुर्यात् मेलनम्। अद्यैव श्रीलंका देशं प्रति अपि प्रस्थितः स्यात् प्रधानमन्त्री नरेन्द्र मोदी। संयुक्त राज्य अमेरिका देशे ट्रम्प इत्येतस्य प्रत्युत्तर प्रदानपरं शुल्कं विरुध्य फ्रांस देशस्य कार्याचरणम्। मैक्रोन इत्येतेन यूरोपीय समवायाः निवेशावरोधनाय कृता अध्यर्थना। अपि च संघ प्रमुखः मोहन भागवतः त्रिदिवसीय प्रवासार्थं वाराणसी नगरं गतः अस्ति। संघटनस्य सुदृढतां शतवर्षपूर्ति सज्जतां च समेत्य अन्य विषयेषु अपि असौ कुर्यात् पदाधिकारिभिः समं चर्चाम्। इदानीं वार्ताः विस्तृतीकृताः। संसदः अर्थसङ्कल्पसत्रस्य द्वितीयचरणस्य अन्तिमं दिनम् अस्ति। तावत् लोकसभायाम् अद्य गोवा राज्यस्य विधानसभा निर्वाचनक्षेत्रेषु अनुसूचितजनजातीनां प्रतिनिधित्वस्य पुनः समायोजन विधेयकम् अधिकृत्य चर्चायै अभ्युपगमनाय प्रस्तुतं स्यात्। एतस्मिन् विधेयके गोवा विधानसभायाम् अनुसूचितजनजातिभ्यः आसनानाम् आरक्षणपरं प्रावधानम् अस्ति। तावत् मध्याह्नानन्तरं सांसदाः लोकसभायां निजविधेयकम् उपस्थापयेयुः। तत्रैव राज्यसभायाः वार्तां कुर्मश्चेत् तत्र विभिन्नविधायिकार्याणि सूचीबद्धानि सन्ति। उच्चसदने अद्य सांसदाः निजविधेयकानि उपस्थापयेयुः। सममेव द्वयोः सदनयोः प्रश्नकालावधौ अद्य विभिन्नैः मन्त्रालयैः महत्वपूर्णाः प्रश्नाः भवेयुः। लोकसभायाः अनन्तरम् अधुना राज्यसभायामपि वक्फ संशोधन विधेयकं पारितं गतम्। राज्यसभायां चर्चायाः अनन्तरं विहिते मतदाने विधेयकस्य पक्षे 28% मतानि, विपक्षे च 95 मतानि आप्तानि। एवं हि ऐतिहासिकं विधेयकम् एतत् संसदः सदनद्वये अपि अनुमतम् अभवत्। इतः पूर्वं राज्यसभायां वक्फ संशोधन विधेयके प्रवृत्तायाः सुविस्तृतचर्चायाः अनन्तरं विपक्षस्य संशोधन प्रस्तावेषु विहिते मतदानक्रमे प्रस्तावाः न अनुताः। विपक्षेण विधेयक संशोधनार्थम् अनेके प्रस्तावाः उपस्थापिताः, परं क्रमशः सर्वे अपि प्रस्तावाः ध्वनिमतेन निरस्तीकृताः। संशोधन प्रस्तावक्रमे तावत् राष्ट्रिय जनता दलस्य मनोज झाः, कांग्रेस दलस्य नासिर हुसैन इत्येषः, राष्ट्रवादी कांग्रेस दलस्य च फौजिया खान इत्येषा संशोधन प्रस्तावान् सदने उपस्थापयन्। ते च प्रस्तावाः सदनेन ध्वनिमतेन न अङ्गीकृताः इति। राज्यसभायां वक्फ संशोधन विधेयके विहिते चर्चाक्रमे केन्द्रीय अल्पसंख्यक प्रकरणानां मन्त्री किरेन रिजिजूः उक्तवान् यत् लोकतन्त्रं समष्ट्या प्रवर्तते। संयुक्त संसदीय समित्याम् अपि यथा बहुमतम् आसीत् तदाधारेण एव निर्णयः स्वीकृतं गतः। परं तदनन्तरमपि विपक्षस्य अनेके परामर्शाः विधेयके सम्मिलिताः सन्ति। लोकतंत्र मेजॉरिटी से चलते हैं। ये तो हो नहीं सकता है कि जिसको कम सीट मिला है उसका हिसाब से सरकार चलेगा, ये तो हो नहीं सकता है। ये लोकतंत्र का ही नियम है, जिसका मेजॉरिटी है वही सरकार होते हैं, और जेपीसी या कोई भी कमेटी है जो मेजॉरिटी होता है वही प्रिवेल करते हैं। लेकिन फिर भी कई सुझाव है
जेपीसी का मेंबर्स को मैं फिर से याद दिलाना चाहता हूं, आप लोग का कहने पर ही जो एग्जिस्टिंग वर्क प्रॉपर्टी बाय यूजर में हमने प्रोस्पेक्टिव किया है, और जो रजिस्टर्ड जो प्रॉपर्टी है जिसका वेल डॉक्यूमेंटेड है उसमें छेड़छाड़ नहीं करेंगे। ये आपका सुझाव पर हुआ है। वक्फ संशोधन विधेयकस्य राज्यसभायाम् अभ्युपगमने राज्यसभायां विपक्षनेता अथ कांग्रेस दलाध्यक्षः मल्लिकार्जुन खड़गे उक्तवान् यत् विधेयकविषये वयं स्वविचारान् प्रशासनस्य समक्षम् उपस्थापयन्। प्रशासनं पूर्वाग्रहेण यतः ग्रस्तमस्ति अतः ते अस्मान् न शृण्वन्ति। ये उनका इंटरप्रिटेशन है, हमारा इंटरप्रिटेशन जो है हमने उनके सामने रखा, लेकिन अगर वो नहीं मानते हैं तो इसका मतलब है कि पहले से वो नकारात्मक स्टैंड लिए हैं, वो उसको आगे चला रहे हैं। लोकसभायां गतदिने तदा नवः इतिहासः रचितं गतः यदा लोकमहत्वविषये 2200 सांसदाः लोकसभायां स्वीयं पक्षम् उपस्थापितवन्तः। प्रायः 5 होरात्मिकी चर्चा समाचरिता। इतः पूर्वं 61,100 सांसदाः लोकमहत्वविषये निजविचारान् उपस्थापितवन्तः आसन्। तावत् लोकसभायाः अध्यक्षस्य ओम बिर्ला इत्येतस्य पदक्रमेण लोकसभायां शून्यकालसमयः संवर्धितं गतः। जनप्रतिनिधिभ्यः संसदि निज निज क्षेत्राणां प्रकरणानाम् उपस्थापनार्थम् अवसरः प्रदत्तं गतः। द्विदिवसीये थाईलैंड यात्राक्रमे प्रधानमंत्री नरेंद्र मोदी अद्य बिम्स्टेक देशानां शिखरसम्मेलने सम्मिलितः भवेत्। एतस्मिन् शिखरसम्मेलने बैंकॉक संकल्पः 2030 इत्याख्यः स्वीकरिष्यते। षष्ठ बिम्स्टेक शिखरसम्मेलनस्य विषयः अस्ति बिम्स्टेक समृद्धः शिथिलः मुक्तः इत्येषः। एतदतिरिच्य प्रधानमंत्री अनेकेषां देशानां नेतृभिः समं द्विपक्षीयां वार्तामपि कुर्यात्। ततः परं प्रधानमंत्री नरेंद्र मोदी स्वीयां थाईलैंड यात्रां सम्पाद्य श्रीलंका देशस्य राष्ट्रपतेः अनुराग कुमार दिसानायके इत्येतस्य निमन्त्रणे श्रीलंकायाः राजकीययात्रायै प्रस्थानं कुर्यात्। थाईलैंड देशस्य यात्रायै गतदिने गतस्य प्रधानमन्त्रिणः नरेंद्र मोदी इत्येतस्य राजधान्यां बैंकॉक नगर्याम् औपचारिकं स्वागतं समाचरितम्। तस्मै गार्ड ऑफ ऑनर इति सैन्यसम्माननं प्रदत्तं गतम्। अत्रान्तरे थाईलैंड देशस्य प्रधानमन्त्रिपदासीना चिनावाट इत्येषा उपस्थिता आसीत्। बैंकॉक नगरं प्राप्तस्य प्रधानमन्त्रिणः मोदिनः उपस्थित्यां भारत थाईलैंड मध्ये प्रतिनिधिमण्डलस्तरीया वार्ता समाचरिता। देशयोः मध्ये भविष्ये सहभागिताम् आलक्ष्य विस्तृतचर्चा सञ्जाता। अत्रान्तरे प्रधानमन्त्री नरेंद्र मोदी थाईलैंड देशे सद्य एव दुरापन्नेन भूकम्पेन जातां क्षतिम् आलक्ष्य संवेदनां व्यक्तवान्। भारत थाईलैंड देशयोः मध्ये 6 सन्धिपत्राणि हस्ताक्षरितं गतानि, यत्र द्वयोः देशयोः मध्ये रणनैतिकसहभागिता निर्माणदिशि संयुक्तघोषणापत्रम्, आंकिकीयक्षेत्रे सहयोगसमेधनं, सूक्ष्मलघूद्योगानां समृद्धिदिशायां सहयोगं, हस्तवेमादिकं च समेत्य भारतस्य पूर्वोत्तरराज्यानां मध्ये सहयोगम् अवलम्ब्य सन्धिज्ञापनं सञ्जातम्। राष्ट्रीय स्वयं सेवक संघस्य सरसंघचालकः डॉक्टर मोहन भागवतः उत्तर प्रदेशस्य प्रवासे अस्ति। तदीयः एषः प्रवासः संघटनस्य दृढीकरणार्थम् उपकल्पते। असौ तत्र पूर्वाञ्चले नूतन कार्यकर्तृ सम्पर्कार्थम् अथ 100-वर्षपूर्तिसज्जार्थं च उपवेशनानि कुर्यात्। तावत् अद्य संघप्रमुखः काशीप्रान्तस्य वरिष्ठप्रचारकैः पदाधिकारिभिः च सह संवादं कुर्यात्। प्रान्तप्रचारकं समेत्य विभागप्रचारकाः अपि उपवेशने अपेक्षिताः सन्ति। तदनन्तरम् असौ सायंकाले काशी हिंदू विश्वविद्यालयस्य राष्ट्रीय प्रौद्योगिकी संस्थानस्य विद्यार्थिभिः सह संवादमपि कुर्यात्। शनिवासरे च मोहन भागवतः श्री काशी विश्वनाथ मन्दिरे महादेवस्य दर्शनं कुर्यात्। भारतेन नवीकरणीयोर्जा क्षेत्रे महती उपलब्धिः समवाप्ता अस्ति। नवीकरणीयोर्जा मन्त्री प्रह्लादः जोशी एतस्मिन् सन्दर्भे उक्तवान् यत् देशस्य नवीकरणीयोर्जा क्षेत्रम् अभूतपूर्वां वृद्धिं करोति इति। तदनुसारेण वृद्धिपरः साम्प्रतिकः कालः उत्कृष्टः अस्ति।
असौ उक्तवान् यत् देशे ऐषमः वित्तवर्षे नवीकरणीयोर्जा क्षमता 25 गीगावाट् मानं यावत् अभिवृद्धा अस्ति, या हि विगतवर्षापेक्षया प्रतिशतं 35 मिता अधिका। असौ एतदपि उक्तवान् यत् सौरोर्जार्थमपि वर्षविशेषः एषः इति। तेन उक्तं यद् वयम् एतस्मिन् वर्षे प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे 100 गीगावाट् मितं लक्ष्यम् अतिक्रान्तवन्तः। तत्रैव प्रधानमन्त्री नरेन्द्रमोदी एक्स इत्येतस्मिन् जनसञ्चारपटले लिखितवान् यत् उत्कृष्टः विकासः यः स्थिरतां प्रति अस्मज्जनानां प्रतिबद्धतां दर्शयति इति। पावनः नवरात्रोत्सवः प्रवर्तमानः अस्ति। पञ्चाङ्गानुसारं नवरात्रस्य अद्य सप्तमी तिथिः अस्ति। भगवत्याः कालरात्रिस्वरूपस्य अद्य अर्चना क्रियमाणा अस्ति। चैत्रमासस्य शुक्लपक्षस्य सप्तम्यां तिथौ भगवत्याः कालरात्रि स्वरूपस्य अर्चना क्रियते। देव्याः एतस्य स्वरूपस्य अर्चनायां तावत् अत्र अवलोकयन्तु एतत् सम्बद्धायाः स्तुतेः अंशम् अथ अस्मान् च अनुज्ञापयन्तु। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।